शांति शांति शांति। माननीया सुबुधा सर्वे मंचासीनस्थ साधव रक्तश्वेतपीतयुक्ता आचार्याश्चन्द्रवासिनम् सुदूरतः समायाताभ्यागतबान्धवा समायमस्यं विवक्ष्यामि गुरुकुलमवश्यकम्। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः इति भारतीय शिक्षा परंपरायाः अमरवाक्यम्। तस्मात् अद्य मया गुरुकुलस्य आवश्यकता इति महत्त्वपूर्ण विषयः विचार्यते। मान्यवर्याः महाभागाः, शिक्षा नाम न केवलं जीविकोपार्जनस्य साधनम् अपितु जीवन निर्माणस्य चरित्र संस्कारस्य आत्मोन्नतेः च आधारः। गुरुकुलमिति किम्? गुरुकुलमिति यत्र शिक्षा गुरुकृपया शिष्य सेवया संस्कारैः सह प्रवहति तदेव गुरुकुलमिति कथ्यते। आचार्यात् पादमादत्ते पादं शिष्याश्वमेधया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च इति स्मृतिवचनं सूचयति यत् गुरुकुले शिक्षा अनुभवेन सेवया साधनया च लभ्यते। भो महानुभावाः, गुरुकुले शिष्यः गुरुं समयान्यसिदन् वेद वेदाङ्गोपनिषद दर्शनेतिहास पुराण स्मृतिग्रन्थान् च अध्येति। आधुनिकशिक्षायाः अपि अध्ययनं करोति। सः गुरुं पितरमिव सेवते। मातृवात् आश्रमं पश्यति, भ्रातृवात् सह शिष्यैः वर्तते। यथा दीपः दीपान्तरं प्रज्वालयति तथा गुरुकुल परंपरा समग्र विश्वे ज्ञानज्योतिं प्रसारयति। मान्यवर्याः सभाध्यक्षाः महानुभावाः, अद्य यदा आधुनिकशिक्षायाः स्तरः बहु दयनीयः। अद्य शिक्षालयेषु अङ्कः प्रधानं, परीक्षा सर्वस्वं, यन्त्राणि गुरवः इव भवन्ति। परन्तु विद्या ददाति विनयं विद्या विनयेन शोभते विद्याधनं सर्वधनं प्रधानम् इत्येतानि सुप्तिमौक्तिकानि विलुप्तानि इव दृश्यन्ते। अद्य छात्रः बुद्धिमान् अस्ति किन्तु विवेकहीनः, सः सर्वज्ञः अस्ति किन्तु संस्कारशून्यः। अद्य शिक्षा डिग्री दातुमर्हति परन्तु चरित्र निर्मातुं न। सा अस्मभ्यं वित्तं तु यच्छति परन्तु वृत्तिं न, विवेकं न, विनयं न। भो महानुभावाः, परन्तु गुरुकुलं तु संस्काराणां खनिः, चरित्रस्य प्रयोगशाला, धर्मस्य जीवत्पाठशाला च। सा विद्या या विमुक्तये इति शास्त्रवचनात् गुरुकुले विद्या मोक्षमार्गदर्शिनी भवति, न तु भोगमार्गदर्शिनी। ब्रह्मचर्यं, संयमः, गुरुसेवा, स्वावलम्बनं, प्रकृति सान्निध्यं, सत्यभाषणं, अहिंसा आचरणम् एते सर्वे गुणाः गुरुकुले स्वाभाविकतया एव वर्धन्ते। गुरुकुले गुरुः न केवलम् अध्यापकः भवति, सः ब्रह्मविद्योपदेष्टा, सन्मार्गोपदेशकः, जीवनस्य शिष्यजीवनस्य आधारः भवति। जहाँ गुरु केवल अध्यापक नहीं जीवन के आधार, जहाँ गुरु केवल अध्यापक नहीं जीवन के आधार, वह गुरुकुल ही रचता है सशक्त भारत का विचार, सशक्त भारत का विचार। मान्याः आचार्य महाभागाः, गुरुकुले शिष्यः गुरुस्य गुरोः सेवां करोति, सः विनयेन शिक्षां गृह्णाति। वयं यान्यानपि च ऋषीणां महर्षीणां च नामानि शुश्रूः ते सर्वे गुरुकुले एव वेदान् पेठुः। यथा महर्षि पतञ्जलिः, महर्षि कपिलः, महर्षि गौतमः प्रभृत्यादयः एते सर्वे गुरुकुले एव वेदान् पेठुः। महानुभावाः, गुरुकुले शिष्यः गुरोः समीपे न्यवसन् सर्वाणि वेदोपनिषद दर्शनानाम् अध्ययनं करोति। आचार्य चाणक्यः चंद्रगुप्तं राष्ट्रनिर्माता करोत्। मर्यादा पुरुषोत्तम श्रीरामचन्द्रः गुरुकुले एव शिक्षां जग्राह। योगेश्वर श्रीकृष्णचन्द्रः गुरुकुलेन एव शिक्षां गृहीत्वा विश्वगुरुः अभवन्। भो महानुभावाः, अद्य यदा समाजे नैतिकमूल्यानि क्षीयन्ते, संस्कृतिः विस्मर्यते, युवकाः दिशाहीनाः भवन्ति,
तदा गुरुकुलमेव दीपस्तंभः भवति। यथा नौका जलराशौ पतिता पताकामिव अन्वेष्यति तथा समाजः गुरुकुलमार्गम् अन्वेष्यति। वयं न वदामः यत् आधुनिकशिक्षा त्याज्या, अपि तु वदामः गुरुकुलीयसंस्कारैः सह आधुनिकशिक्षा संयोजनीया। यतः संस्कारविहीना विद्या शस्त्रविहीना सेना इव निष्फला भवति। अतः अहं भूयो भूया भवतः निवेदयामि यत् गुरुकुलीयशिक्षापद्धतैः गुरुकुलैः चैव भारतस्य पुनरुत्थानं राष्ट्रस्य निर्माणं च भविष्यति। अन्यच्च भारतः विश्वगुरुत्वस्य शिखरम् अचिरं प्राप्स्यति। अहं मम वाणीम् एतैः शब्दैः विरमामि। यत्र गुरुकुलाः तत्र संस्काराः, यत्र संस्काराः तत्र चरित्रनिर्माणं, यत्र चरित्रनिर्माणं तत्र राष्ट्रस्य उज्ज्वलभविष्यत्। धन्यवादाः इत्येवम्।